हिरण्यवण्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावहा हज्जातवेदो लक्ष्मि मनपगामिनी यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रदमध्यां हस्तिनाथप्रबोधिनी ईं श्रियं देवीमुपक्वये श्रीर्मा देवी जुषतां कांसो ओस्मितां हिरण्यप्राकारमार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां त्रामिहो पक्वये श्रियं चन्द्रां प्रभासाम् यशसाज्वलन्तीं श्रियं लोके देवजुष्ठामुदारा आम् पद्मिनीमीं शरणमहं प्रबद्धे अलक्ष्मीर्मे नस्य तां त्वां वृणे आदित्य वर्णे तपसो दिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानुदन्तु तरायाश्च वाक्या अलक्ष्मी